दक्षिणकार्यं विहाय नमः कुङ्कुमार्चनं समर्पयामि ओम भूहि प्रसमायुक्तो नागवल्ली विराजित कर्पूर सुवर्ण संयुक्तो तांबूलो प्रतिष्ठिता नारिकेलगन्धत्वे कदली फलतांबूलं निवेदनन्तरम् आचमनीयं समर्पयामि ओम योपात्मं वेद उत्पवान् प्रजावान् सुमान् भवति चन्द्रमाः उत्पवान् प्रजावान् सुमान् भवति एवं वेद योपाम् आयुधनं वेद आयुधनवान् भवति वेदोक्तमन्त्रपुष्प स्वर्णमङ्गलं समर्पयामि अस्य देवदेवस्य अकार उकार ओंकार प्रणवाकार नादुबिन्दुगलानि द्वायुरूपाय दक्षिणायं विहाय ओम दरं दरं नित्यसागिने नमो वयं वै श्रवणाय कुर्मः शमे गामाय विद्यो कामेश्वरो वै श्रवणायो कुबेराय वै श्रवणाय महाराजाय नमः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके